राधेकृष्ण। ओम श्री गुरुभ्यो नमः। श्रीमन्नारायणीयं दशकं नंबर 49 बृन्दावन प्रवेशः। ट्यून् मोक्ष। भवत्प्रभावा विदुरा हि गोपाः तरुप्रभादादिकमत्र गोष्ठे अहेतुमुत्पादकणं विशङ्क्य प्रयातुमन्यत्र मनो विधेनुः। तत्रोपनन्दापित गोपवर्यः जगौ भवत्प्रेरणयैव नूनम् इतः प्रतीच्यां विपिनं मनोज्ञं बृन्दावनं नाम विराजदीति। बृहद्वनं तत् खलु नन्दमुख्याः विदाय कौष्ठीनमदक्षणेन त्वदन्विदत्त्वज्जननी निविष्ट गरिष्ठयानानुगता विचेलुः। अणो मनोज्ञध्वनितेनुपाली कुरप्रणाधान्तरतो वधूभिः भवद्विनोदालपिताक्षराणि प्रपीयनाज्ञायतमार्कदैत्यम्। निरीक्ष्य बृन्दावनमीशनन्दत् प्रसूनकुन्दप्रमुखद्रुमौकम् अमो तथा शाक्वलसान्द्रलक्ष्म्या हरिन्मणिकुट्टिमपुष्टशोभम्। नवाकनिर्व्यूढनिवासभेदेषु अशेषगोपेषु सुखासितेषु वनश्रियं गोपकिशोरपाली विमिश्रितः पर्यकलोकतास्त्वम्। अरालमार्गागतनिर्मलाभां मरालकूजाकृतनर्मलापां निरन्तरस्मेरसरोजवक्त्रां कलिन्दकन्यां समलोकयस्त्वम्। मयूरकेकाशतलोपनीयं मयूखमालाशबलं मणीनां विरिञ्जलोकस्पृशमुच्चशृङ्गैः गिरिं च गोवर्धनमैक्षतास्त्वम्। समं ततो गोपकुमारकैस्त्वं समन्ततो यत्र वनान्तमागाः ततस्ततस्तां कुटिलामपश्यः कलिन्दजां राघवतीमिवैकाम्। तथा वितेऽस्मिन् विपिने पशव्ये समुत्सुको वत्सगणप्रचारे चरन् स रामोदकुमारकैस्त्वं समीरगेहाधिपपाहि रोगात्। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। सर्वत्र गोविन्दनाम सङ्कीर्तनं। गोविन्द गोविन्द। राधेकृष्ण।